अद्य हरि ओं विष्णुर विष्णु विष्णु नमः परमात्मने। श्री ब्रह्म पुराण पुरुषोत्तम अर्धपृथिव्यां जम्बूद्वीपे भरतखंडे आर्यावर्तांतर्गत हिम पर्वतक देशे अहवर्षे श्री सिद्धार्थीनाम संवत्सरे रविदेवता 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 उत्तरायणे मासानाम् उत्तमे मासे मीनार्के चैत्रमासस्य चैत्र कृष्णपक्षायां योगकर्ण तिथिवासर संयुक्तायां तथा च मनोवांछित फलप्राप्ति कामना निमित्तकेन शाण्डिल्य गोत्रो उत्पन्नस्य तुलाधर राशि राकेश कुमार जी यजमानस्य जन्म उत्सव समारोह मध्ये महारुद्र महामृत्युंजय देव प्रीत्यर्थे आशीर्वाद प्राप्ति कामना निमित्तकेन पंचामृत रुद्राभिषेक जलाभिषेक पाठ पूजन पूर्वक वरणहञ्च करिष्ये। तन्मे मनः शुभसङ्कल्पमस्तु। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्मा मे अस्तु सदा शिवों। हर हर हर।